നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्य राजधान्याम् अनन्तपुरी नगर्यां स्वप्न मेट्रो पद्धत्याः DPR अथवा बृहत् पद्धति निवेदनं द्विवार आभ्यन्तरे डेल्ही मेट्रो रेल संघः केरळसर्वकाराय दास्यति। अनुमतिं लब्ध्वा झटित्येव निर्माणप्रवर्तनानि आरब्धुं केरळ सर्वकारौ सज्जौ भवतः। नूतन बन्धाद्वारा 21 किलोमीटर रथ्या पापनंगोड देशादारभ्य इंजक्कल देशं यावत् रथ्यामार्गः अस्ति। आहत्य 27 निस्थानकेन्द्राणि सन्ति। 8,000 कोटि रूप्यकाणि व्ययीकृत्य क्रियमाणायाः पद्धत्याः 60% ऋणद्वारा केन्द्रराज्यसर्वकारौ 20% च समाहृत्य एव एषा पद्धतिः। आकाशमार्गादेव मेट्रो यात्राविभावनं कृता अस्ति। भारतराष्ट्र स्थलसेनामेधावी नायकस्थाने लेफ्टिनेंट जनरल श्री धीरज सेत् महोदयं केन्द्रसर्वकारः नियुक्तवान् अस्ति। जून मासस्य 30 दिने सः अधिकारपदम् आरुह्यति। वर्तमानकाल मेधावी जनरल उपेन्द्र द्विवेदी महोदयः विरमिते स्थाने एव अस्य प्रवेशनम्। इयत्कालं सेनायाः उपमेधावी स्थाने सः कर्म करोति स्म। राष्ट्रपति श्रीमती द्रौपदी मुर्मू अस्य निर्णयस्य अङ्गीकारम् अदात्। 1929 वर्षादारभ्य 40 वर्षाः महाशयः अयं थलसेनायां विविध पदस्थानानि अलङ्कृतवान्। आशंसाः। धन्यवादः।